गुरुभ्यो नमः। ॐ नमो नारायणाय। नारायणीयम् अथ तृतीयं दशकम्। पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः, स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः। चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममून्, अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान्। गदक्लिष्टं कष्टं तव चरणसेवारसभरेऽपि, अनासक्तं चित्तं भवति भत विष्णो कुरु दयाम्। भवत्पादाम्भोजस्मरणरसिको नाम निवहान्, अहं गायं गायकुहचन विवत्स्यामि विजने। कृपा ते जाता चेत् किमिव न हि लभ्यन्तनुभृतां, मदीयक्लेशौघप्रशमनदशानामकियते। न के लोकेऽस्मिन् न निशयति शोकाभिरहिताः, भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते। मुनिप्रौढारूढा जगति खलु गूढात्मगतयः, भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः। चरन्तीश स्वैरं सततपरिनिर्भातपरचित्, सदानन्दाद्वैतप्रसरपरिमग्नाः किमपरम्। भवद्भक्तिस्पीता भवतु मम सैव प्रशमयेत्, अशेषक्लेशौघं न खलु हृदि सन्देहगणिका। न चेद्व्यासस्योक्तिस्तव च वचनन्नैकमवचः, भवेन्मिथ्यारथ्या पुरुषवचनप्रायमखिलम्। भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात्, किमप्यारूढा चेदखिल परितापप्रशमने। पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन्, महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरम्। विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसं, भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ। भवन्मूर्त्यालोके नयनमथ ते पादतुलसी, परिग्राणिग्राणं श्रवणमपि ते चारुचरिते। प्रभूतादिव्याधिप्रसभचलिते मामकहृदित्, त्वदीयं तद्रूपं परमरसचिद्रूपमुदीयात्। उदञ्चद्रोमाञ्चो गलितबहुहर्षाश्रुनिवहः, यथा विस्मर्यासन् दुरुपशमपीडापरिभवान्। मरुद्गेहाधीश त्वयि खलु पराञ्चोऽपि सुखिनः, भवत्स्नेही सोऽहं शुबहु परितप्ये च किमिदम्। अकीर्तिस्ते माभूद्वरदगदभारं प्रशमयन्, भवद्भक्तोत्तंसं झटिति कुरु मां कंसदमन। किमुक्तैर्भूयोभिस्तव हि करुणा यावदुदीयाद्, अहं तावद्देव प्रहितविविधार्थप्रलपितः। पुरः क्लुप्ते पादे वरद तव नेष्यामि निवसान्, यथाशक्ति
व्यक्तन्नतिनुतिनिषेवा विरचयन्। इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं भक्तिप्रार्थनचेति तृतीयं दशकं समाप्तम्। नारायणखिलगुरो भगवन्नमस्ते। गुरुभ्यो नमः।